गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्मा गुरुर गुरुर गुरु तस्मै श्रीगुरवे नमः त्रैलोक्यसम्पदालेख्य समुल्लेखनभित्तये सच्चिदानन्दरूपाय शिवाय ब्रह्मणे नमः यद्भासा भासते विश्वं यत्सुखेनानुमोदते नमस्तस्मै विभवाय परात्मने यामाहु सर्वलोकानां प्रकृतिं शास्त्रपारगा तां धर्मचारिणीं शम्भोः प्रणमा परां शिवा यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोसंस्मरणात् पुंसां सर्वतो जयमङ्गलम् वक्रतुण्डामहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवान् सर्वकार्येषु सर्वदा नमस्ते शारदे देवी काश्मीरपुरवासिनी महं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे विवसम्पृप्तो वागर्था प्रतिपत्तये जगतः वन्दे पार्वती परमेश्वरो मङ्गलं भगवान् विष्णुः मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षो मङ्गलं गरुडध्वजः नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते, ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते। ते